अथ शनि कवचम्। ॐ अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शूं कीलकं। शनैश्चर प्रीत्यर्थे पाठे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्तास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदनमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु कर्णो यमानुजः, नाशां वैवस्वतः पातु मुखं मे भास्करः सदा, स्निग्धकण्ठस्य मे कण्ठभुजौ पातु महाभुजः, स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः, वक्षः पातु यमभ्राता कुक्षिं पातस्वितस्तथा, नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा, उरुममान्तकः पातु यमो यानुयुगं तथा, पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दकः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः, न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतद् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री शनिकवचं सम्पूर्णम्। अथ शनिकवचम्। ॐ अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शूं कीलकं। शनैश्चर प्रीत्यर्थे पाठे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्तास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदनमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु कर्णो यमानुजः। नाशां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठभुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातस्वितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो यानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दकः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्मद्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतद् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री शनिकवचं सम्पूर्णम्। अथ शनिकवचम्। ॐ अस्य श्री शनैश्चरकवचस्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शूं कीलकं, शनैश्चर प्रीत्यर्थे पाठे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्तास्त्रकरो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य शौरेरिदनमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकम्। शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजः। नाशां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठभुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातस्वितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो यानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दकः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्मद्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतद् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री शनिकवचं सम्पूर्णम्। अथ शनिकवचम्। ॐ अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शूं कीलकं, शनैश्चर प्रीत्यर्थे पाठे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्तास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद् वरदः प्रशान्तः। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदनमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः, नेत्रे छायात्मजः पातु कर्णो यमानुजः, नाशां वैवस्वतः पातु मुखं मे भास्करः सदा, स्निग्धकण्ठस्य मे कण्ठभुजौ पातु महाभुजः, स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः, वक्षः पातु यमभ्राता कुक्षिं पातस्वितस्तथा, नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा, उरुममान्तकः पातु यमो यानुयुगं तथा, पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः, अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दकः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः, न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतद् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री शनिकवचं सम्पूर्णम्। अथ शनिकवचम्। ॐ अस्य श्री शनैश्चर कवच स्तोत्रमन्त्रस्य कश्यप ऋषिः, अनुष्टुप् छन्दः, शनैश्चरो देवता, श्रीं शक्तिः, शूं कीलकं, शनैश्चर प्रीत्यर्थे पाठे विनियोगः। नीलाम्बरो नीलवपुः किरीटी गृद्धस्थितस्तास्त्रकरो धनुष्मान् चतुर्भुजः सूर्यसुतः प्रसन्नः। सदा मम स्याद्वरदः प्रशान्तः। शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य शौरेरिदनमुत्तमम्। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णो यमानुजः। नाशां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठस्य मे कण्ठभुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पातस्वितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो यानुयुगं तथा। पदौ मन्दगतिः पातु सर्वाङ्ग पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दकः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवन्ति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतद् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा। जन्मलग्नस्थितान् दोषान् सर्वान् नाशयते प्रभुः। इति श्री शनिकवचं सम्पूर्णम्।